श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देवे च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। त्रयोविंशः सर्गः। त्रयोविंशः सर्गः। राक्षसी प्ररोचनम्। राक्षसी प्ररोचनम्। इत्युक्त्वा मैथिलीं राजा। इत्युक्त्वा मैथिलीं राजा। रावणः शत्रुरावणः। रावणः शत्रुरावणः। इत्युक्त्वा मैथिलीं राजा। इत्युक्त्वा मैथिलीं राजा। रावणः शत्रुरावणः। रावणः शत्रुरावणः। सन्दिश्य च ततः सर्वा। सन्दिश्य च ततः सर्वा। राक्षसी निर्जगामः। राक्षसीर्निर्जगामः। सन्दिश्य च ततः सर्वा। सन्दिश्य च ततः सर्वा। राक्षसी निर्जगामः। राक्षसीर्निर्जगामः। इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिश्य च ततः सर्वा राक्षसीर्निर्जगामः। निष्क्रान्ते राक्षसेन्द्रे तु। निष्क्रान्ते राक्षसेन्द्रे तु। पुनरन्तः पुरं गते। पुनरन्तः पुरं गते। निष्क्रान्ते राक्षसेन्द्रे तु। निष्क्रान्ते राक्षसेन्द्रे तु। पुनरन्तः पुरं गते। पुनरन्तः पुरं गते। राक्षस्यो भीमरूपास्ताः। राक्षस्यो भीमरूपास्ताः। सीतां समभिदुद्रुवुः। सीतां समभिदुद्रुवुः। राक्षस्यो भीमरूपास्ताः। राक्षस्यो भीमरूपास्ताः। सीतां समभिदुद्रुवुः। सीतां समभिदुद्रुवुः। निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तःपुरं गते राक्षस्यो भीमरूपास्ताः सीतां समभिदुद्रुवुः। ततः सीतामुपागम्य। ततः सीतामुपागम्य। राक्षस्य क्रोधमूर्छिताः। राक्षस्य क्रोधमूर्छिताः। ततः सीतामुपागम्य। ततः सीतामुपागम्य। राक्षस्य क्रोधमूर्छिताः। राक्षस्य क्रोधमूर्छिताः। परं परुषया वाचा। परं परुषया वाचा। वैदेहीमिदमब्रुवन्। वैदेहीमिदमब्रुवन्। परं परुषया वाचा। परं परुषया वाचा। वैदेहीमिदमब्रुवन्। वैदेहीमिदमब्रुवन्। ततः सीतामुपागम्य राक्षस्य क्रोधमूर्छिताः परं परुषया वाचा वैदेहीमिदमब्रुवन्। पौलस्त्यस्य वरिष्ठस्य। पौलस्त्यस्य वरिष्ठस्य। रावणस्य महात्मनः। रावणस्य महात्मनः। पौलस्त्यस्य वरिष्ठस्य। पौलस्त्यस्य वरिष्ठस्य। रावणस्य महात्मनः। रावणस्य महात्मनः। दशग्रीवस्य भार्यात्वं। दशग्रीवस्य भार्यात्वं। सीतेन बहुमन्यसे। सीतेन बहुमन्यसे। दशग्रीवस्य भार्यात्वं। दशग्रीवस्य भार्यात्वं। सीतेन बहुमन्यसे। सीतेन बहुमन्यसे। पौलस्तस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्यात्वं सीतेन बहुमन्यसे। ततस्त्वेकजटा नाम ततस्त्वेकजटा नाम राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। ततस्त्वेकजटा नाम ततस्त्वेकजटा नाम राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। आमन्त्र्य क्रोधतां राक्षी आमन्त्र्य क्रोधतां राक्षी सीतां करतलोदरीम्। सीतां करतलोदरीम्। आमन्त्र्य क्रोधतां राक्षी आमन्त्र्य क्रोधतां राक्षी सीतां करतलोदरीम्। सीतां करतलोदरीम्। ततस्त्वेकजटा नाम राक्षसी वाक्यमब्रवीत्। आमन्त्र्य क्रोधतां राक्षी सीतां करतलोदरीम्। प्रजापतीनां षण्णां तु प्रजापतीनां षण्णां तु चतुर्थो यः प्रजापतिः। चतुर्थो यः प्रजापतिः। प्रजापतीनां षण्णां तु प्रजापतीनां षण्णां तु चतुर्थो यः प्रजापतिः। चतुर्थो यः प्रजापतिः। मानसो ब्रह्मणः पुत्रः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः। पुलस्य इति विश्रुतः। मानसो ब्रह्मणः पुत्रः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः। पुलस्य इति विश्रुतः। प्रजापतीनां षण्णां तु चतुर्थो यः प्रजापतिः। मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः। पुलस्त्यस्य तु तेजस्वी पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसः सुतः। महर्षिर्मानसः सुतः। पुलस्त्यस्य तु तेजस्वी पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसः सुतः। महर्षिर्मानसः सुतः। नाम्ना स विश्रवा नाम नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः। प्रजापतिसमप्रभः। नाम्ना स विश्रवा नाम नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः। प्रजापतिसमप्रभः। पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसः सुतः। नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः। तस्य पुत्रो विशालाक्षी तस्य पुत्रो विशालाक्षी रावणः शत्रुरावणः। रावणः शत्रुरावणः। तस्य पुत्रो विशालाक्षी तस्य पुत्रो विशालाक्षी रावणः शत्रुरावणः। रावणः शत्रुरावणः। तस्य त्वं राक्षसेन्द्रस्य तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। भार्या भवितुमर्हसि। तस्य त्वं राक्षसेन्द्रस्य तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। भार्या भवितुमर्हसि। तस्य पुत्रो विशालाक्षी रावणः शत्रुरावणः। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। मयोक्तं चारु सर्वाङ्गी मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे। वाक्यं किं नानुमन्यसे। मयोक्तं चारु सर्वाङ्गी मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे। वाक्यं किं नानुमन्यसे। ततो हरिजटा नाम ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। ततो हरिजटा नाम ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे। ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत्। विवर्त्य नयने कोपात् विवर्त्य नयने कोपात् मार्जारसदृशे क्षणा। मार्जारसदृशे क्षणा। विवर्त्य नयने कोपात्। विवर्त्य नयने कोपात्। मार्जार सदृशे क्षणा। मार्जार सदृशे क्षणा। येन देवास्त्रयस्त्रिंशत्। येन देवास्त्रयस्त्रिंशत्। देवराजश्च निर्जिताः। देवराजश्च निर्जिताः। येन देवास्त्रयस्त्रिंशत्। येन देवास्त्रयस्त्रिंशत्। देवराजश्च निर्जिताः। देवराजश्च निर्जिताः। विवर्त्य नयने कोपात् मार्जार सदृशे क्षणा। येन देवास्त्रयस्त्रिंशत् देवराजश्च निर्जिताः। तस्य त्वं राक्षसेन्द्रस्य। तस्य त्वं राक्षसेन्द्रस्य। भार्या भवितुमर्हसि। भार्या भवितुमर्हसि। तस्य त्वं राक्षसेन्द्रस्य। तस्य त्वं राक्षसेन्द्रस्य। भार्या भवितुमर्हसि। भार्या भवितुमर्हसि। ततस्तु प्रघसा नाम। ततस्तु प्रकसा नाम। राक्षसी क्रोधमूर्छिता। राक्षसी क्रोधमूर्छिता। ततस्तु प्रघसा नाम। ततस्तु प्रकसा नाम। राक्षसी क्रोधमूर्छिता। राक्षसी क्रोधमूर्छिता। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। ततस्तु प्रकसा नाम राक्षसी क्रोधमूर्छिता। भर्त्स्ययन्ती तदा घोरम्। भर्त्सयन्ती तदा घोरम्। इदं वचनमब्रवीत्। इदं वचनमब्रवीत्। भर्त्स्ययन्ती तदा घोरम्। भर्त्सयन्ती तदा घोरम्। इदं वचनमब्रवीत्। इदं वचनमब्रवीत्। वीर्योक्तिसिक्तस्य शूरस्य। वीर्योऽसिक्तस्य शूरस्य। सङ्ग्रामेष्वनिवर्तिनः। सङ्ग्रामेष्वनिवर्तिनः। वीर्योक्सिक्तस्य शूरस्य। वीर्योऽसिक्तस्य शूरस्य। सङ्ग्रामेष्वनिवर्तिनः। सङ्ग्रामेष्वनिवर्तिनः। वीर्योक्सिक्तस्य शूरस्य। वीर्योऽसिक्तस्य शूरस्य। सङ्ग्रामेष्वनिवर्तिनः। सङ्ग्रामेष्वनिवर्तिनः। वत्सयन्ती तदा घोरम् इदं वचनमब्रवीत्। वीर्योत्सिक्तस्य शूरस्य सङ्ग्रामेष्वनिवर्तिनः। बलिनो वीर्ययुक्तस्य। बलिनो वीर्ययुक्तस्य। भार्या त्वं किं न लिप्ससे। भार्या त्वं किं न लिप्ससे। बलिनो वीर्ययुक्तस्य। बलिनो वीर्ययुक्तस्य। भार्या त्वं किं न लिप्ससे। भार्या त्वं किं न लिप्ससे। प्रियां बहुमतां भार्यां। प्रियां बहुमतां भार्यां। त्यक्त्वा राजा महाबलः। त्यक्त्वा राजा महाबलः। प्रियां बहुमतां भार्यां। प्रियां बहुमतां भार्यां। त्यक्त्वा राजा महाबलः। त्यक्त्वा राजा महाबलः। बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लिप्ससे। प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः। सर्वासां च महाभागां। सर्वासां च महाभागां। त्वामुपैष्यति रावणः। त्वामुपैष्यति रावणः। सर्वासां च महाभागां। सर्वासां च महाभागां। त्वामुपैष्यति रावणः। त्वामुपैष्यति रावणः। समृद्धं स्त्रीसहस्रेण। समृद्धं स्त्रीसहस्रेण। नानारत्नोपशोभितम्। नानारत्नोपशोभितम्। समृद्धं स्त्रीसहस्रेण। समृद्धं स्त्रीसहस्रेण। नानारत्नोपशोभितम्। नानारत्नोपशोभितम्। सर्वासां च महाभागां त्वामुपैष्यति रावणः। समृद्धं स्त्रीसहस्रेण नानारत्नोपशोभितम्। शोभितम्। अन्तःपुरं समुत्सृज्य। अन्तःपुरं समुत्सृज्य। त्वामुपैष्यति रावणः। त्वामुपैष्यति रावणः। अन्तःपुरं समुत्सृज्य। अन्तःपुरं समुत्सृज्य। त्वामुपैष्यति रावणः। त्वामुपैष्यति रावणः। अन्या तु विकटा नाम। अन्या तु विकटा नाम। राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। अन्या तु विकटा नाम। अन्या तु विकटा नाम। राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। अन्तःपुरं समुत्सृज्य त्वामुपैष्यति रावणः। अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत्। असकृद्देवता युद्धे। असकृद्देवता युद्धे। नागगन्धर्वदानवाः। नागगन्धर्वदानवाः। असकृद्देवता युद्धे। असकृद्देवता युद्धे। नागगन्धर्वदानवाः। नागगन्धर्वदानवाः। निर्जिता समरे येन। निर्जिता समरे येन। स ते पार्श्वमुपागतः। स ते पार्श्वमुपागतः। निर्जिता समरे येन। निर्जिता समरे येन। स ते पार्श्वमुपागतः। स ते पार्श्वमुपागतः। असकृद्देवता युद्धे नागगन्धर्वदानवाः। निर्जिता समरे येन स ते पार्श्वमुपागतः। तस्य सर्वसमृद्धस्य। तस्य सर्वसमृद्धस्य। रावणस्य महात्मनः। रावणस्य महात्मनः। तस्य सर्वसमृद्धस्य। तस्य सर्वसमृद्धस्य। रावणस्य महात्मनः। रावणस्य महात्मनः। किमद्य राक्षसेन्द्रस्य। किमद्य राक्षसेन्द्रस्य। भार्या त्वं नेच्छसेध मे। भार्या त्वं नेच्छसेध मे। किमद्य राक्षसेन्द्रस्य। किमद्य राक्षसेन्द्रस्य। भार्या त्वं नेच्छसेध मे। भार्या त्वं नेच्छसेध मे। तस्य सर्वसमृद्धस्य रावणस्य महात्मनः। किमद्य राक्षसेन्द्रस्य भार्या त्वं नेच्छसेध मे। ततस्तु दुर्मुखी नाम। ततस्तु दुर्मुखी नाम। राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। ततस्तु दुर्मुखी नाम। ततस्तु दुर्मुखी नाम। राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। यस्य सूर्यो न तपति। यस्य सूर्यो न तपति। भीतो यस्य च मारुतः। भीतो यस्य च मारुतः। यस्य सूर्यो न तपति। यस्य सूर्यो न तपति। भीतो यस्य च मारुतः। भीतो यस्य च मारुतः। ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत्। यस्य सूर्यो न तपति भीतो यस्य च मारुतः। नवाति चासितापाङ्गी। नवाति चासितापाङ्गी। किं त्वं तस्य न तिष्ठसि। किं त्वं तस्य न तिष्ठसि। नवाति चासितापाङ्गी। नवाति चासितापाङ्गी। किं त्वं तस्य न तिष्ठसि। किं त्वं तस्य न तिष्ठसि। पुष्पवृष्टिं च तरवः। पुष्पवृष्टिं च तरवः। मुमुचुर्यस्य वै भयात्। मुमुचुर्यस्य वै भयात्। पुष्पवृष्टिं च तरवः। पुष्पवृष्टिं च तरवः। मुमुचुर्यस्य वै भयात्। मुमुचुर्यस्य वै भयात्। नवाति चासितापाङ्गी किं त्वं तस्य न तिष्ठसि। पुष्पवृष्टिं च तरवः। मुमुचुर्यस्य वै भयात्। शैलाश्च शुभ्रूपानीयम्। शैलाश्च शुभ्रूपाणीयम्। जलदाश्च यदेच्छति। जलदाश्च यदेच्छति। शैलाश्च शुभ्रूपानीयम्। शैलाश्च शुभ्रूपाणीयम्। जलदाश्च यदेच्छति। जलदाश्च यदेच्छति। तस्य नैरुतराजस्य। तस्य नैरुतराजस्य। राजराजस्य भामिनी। राजराजस्य भामिनी। तस्य नैरुतराजस्य। तस्य नैरुतराजस्य। राजराजस्य भामिनी। राजराजस्य भामिनी। शैलाश्च शुभ्रुपाणीयम् जलदाश्च यदेच्छति। तस्य नैरुतराजस्य राजराजस्य भामिनी। किं त्वं न कुरुषे बुद्धिं। किं त्वं न कुरुषे बुद्धिं। भार्यार्थे रावणस्य हि। भार्यार्थे रावणस्य हि। किं त्वं न कुरुषे बुद्धिं। किं त्वं न कुरुषे बुद्धिं। भार्यार्थे रावणस्य हि। भार्यार्थे रावणस्य हि। साधु ते तत्त्वतो देवी। साधु ते तत्त्वतो देवी। कथितं साधु भामिनी। कथितं साधु भामिनी। साधु ते तत्त्वतो देवी। साधु ते तत्त्वतो देवी। कथितं साधु भामिनी। कथितं साधु भामिनी। गृहाण सुस्मिते वाक्यं। गृहाण सुस्मिते वाक्यम्। अन्यथा न भविष्यसि। अन्यथा न भविष्यसि। गृहाण सुस्मिते वाक्यं। गृहाण सुस्मिते वाक्यम्। अन्यथा न भविष्यसि। अन्यथा न भविष्यसि। किं त्वं न कुरुषे बुद्धिं। भार्या ते रावणस्य हि। साधु ते तत्त्वतो देवी। कथितं साधु भामिनी। गृहाण सुस्मिते वाक्यम्। अन्यथा न भविष्यसि। इत्यार्षे। इत्यार्षे। श्रीमद् रामायणे। श्रीमद् रामायणे। वाल्मीकीये। वाल्मीकीये। आदिकाव्ये। आदिकाव्ये। चतुर्विंशतिसहस्रिकायां। चतुर्विंशतिसहस्रिकायां। संहितायां। संहितायां। सुन्दरकाण्डे। सुन्दरकाण्डे। राक्षसी प्ररोचनं नाम। राक्षसी प्ररोचनं नाम। त्रयोविंशः सर्गः। त्रयोविंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम।